അവത്ര ഗോവിമ സങ്കീർത്തോവി ദശകം എംപത്തിരണ്ട് പ്രത്യുനോ റൗക്മേയ സകലു തവ കലാ ശംബരെ ഹൃദസ്തം ഹരയാസഹ് നിജപുരമഹര രുമ്യം ചനിയം തത്പുത്രോ അതാ നിരുദ്ധോ गुणनिधिरवहत् रोचनां रुक्मिपौत्रीं तत्रोद्वाघे गतस्त्वं न्यवतिमुसलिना मुसलिना रुक्म्यभिद्युतवैरात् भानस्य सा बलिसुधस्य सहस्रबाहोर्माहेश्वरस्य महिता दुहिता किलोषा त्वद्भौत्रमेन अनिरुद्धमदृष्टपूर्वं स्वप्नेऽनुबूय भगवन् विरहातुराबोत् योगिन् यदीव कुशला खलु चित्रलेखा तस्या सखी विलिखति तरुणा न विदितं निशायाम् आनेष्टयोगफलदो भवतो न गेतान् कन्यापुरे दयितया सुकमारमन्तं चैनं कदञ्चन भवन्तु श्री सर्वबन्धो श्रीनारदोक्तदुदन्त दुरन्तरोषस् त्वं तस्य शोनितपुरं यदुभिर्यरुन्दाः पुरी फालक्षैलप्रिय दुहितृनाथोऽस्य भगवान् समं भूधव्रातयेदु पलमशङ्खं निरुरुते महाप्राणो भानो झटिति युयुतानेन युयुते गुहप्रत्युम्नेन त्वमपि पुरहन्त्रा जगटिषे निरुद्धासे शास्त्रे मुमुहुषिधवास्त्रेण गिरिसे धृदा भूता प्रमतकुलवीरा प्रमदिताः परा स्कन्दस्कन्दः कुसुमशरबाणैश्च सशिव सकुम्पाण्डो पाण्डं नवमिव फले नासु बिबिते चापानां पञ्चसत्या प्रसपमुपगते चिन्नचापेदपाने व्यर्थे या ते समेदो ज्वरपतिरचनैर् अज्वरे त्वज्वरेण ज्ञानी तुत्वादत्त्वा तव चरितजुषां विज्वरं सज्वरोगात् प्रायोन्तर्ज्ञवन्तो पि च बहुतमसा रौत्रचेष्टा हि रौत्राः भानं नानायुधोऽक्रं पुनरविपतितं दर्पदोषाद्विधन्वन् निर्नो नाशेषतोषं सभति शङ्करेणो भग्वीतः तत्वाचाचिष्टबाहु विदयमुभयतो निर्भयं तत्प्रियं तं मुक्त्वा तत्तत्तमानो निजपुरमगमसा निरुद्धसहोषः मुहुस्तावच्चक्रं वरुणमजयो नन्दहरणे यमं पालानीदौ तवतः न विदिम्बत्सस्तेये नीलसकं ये गिरिशमिह बाणस्य समरे विभो विश्वोत्कर्षे ततयमवतारे जयति ते द्विजरुषा गृहलासवभोर्धरं नृगनृभं पालय मापयन् निजजने द्विजभक्तिमनुत्तमा उपतिशन्भवनेश्वर पाहि मां सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा